ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं भरते कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम्। श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। अरविंद जी, फर्स्ट यू, followed by Sonali ji, then Geeta ji, then Renuka and Kiran ji, Usha ji, and finally Shanta ji. Okay, same order. ॐ अथ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम्। श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ॐ अथ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम्। श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ॐ अथ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम्। श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ॐ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम्। श्रीमहाकाली प्रीत्यर्थम् धर्म अर्थ जपे विनियोगः। ॐ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम्। श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ॐ प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम्
अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। Next person. அடுத்து நானா? Come on, last இன்னைக்கு தான். ஓகே. प्रथमोऽध्यायः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दाशक्तिः, रक्तदन्तिका बीजम्, अग्निस्तत्त्वं, ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। गायत्री छन्दः. Gayatri is Ikaranta. Long vowel, not Gayatri. गायत्री That's छन्दः। okay. Okay. Just tell it. All of you. Dhyanam Om Khadgam Chakragadeshu Chapaparigham Chulam Bushundim Shiraha Shankam Sandhadhathim Karaistrinayanam Sarvanga Bhushavratam नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरो कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजौ हन्तुं मधुं कैटभम्। ॐ कमलजौ. नमश्चण्डिकाय। Not Kamalajau. Kamalajau. कमलजो हन्तु मधुं कैटभम्। ॐ नमश्चण्डिकायै। नीलाश्मद्युतिमास्य पाददशकाम्. ध्यानम् ॐ
खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं सन्ददतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमहस्य पाददशकां सेवे महाकालिकाम् यामस्तौत्स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ॐ नमश्चण्डिकायै Ushaji, you have a cutout of some political figure behind you. It's A me spiritual only. figure. Okay. I thought you Jaya were a Lalita. fan of her. Oh, okay. Yes. Next person. ओके ॐ खड्गं चक्रगतेषु चापपरिघान् शूलं भुशुण्डीं शिरः शङ्खं छन्ददधीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् ॐ नमः शण्डिकायै Loka number 35. I think 34 was the last sloka. Now 35. Markandeya uvacha tatastau sahitau vipratam munim samupasthitau. मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ मार्कण्डे उवाच ततस्तौ सहितौ विप्रं तं मुनिं समुपस्थितौ Not Vipram. Vipra only. ततस्तौ सहितो विप्र तं मुनिं समुपस्थितौ मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ Vipra is Sambodhana. Hey Vipra. When Markandeya says, Markandeya Vacha, Tataha, then Sahitau together, those two people, Swaratha and Samadhi, Sahitau together, Tam Munim, that hermitage of the Muni which they found in the forest. The Muni is called Medhaha. Samupastitau, they approach with the Muni, the sage. They went to his ashram. Okay. Samadhirnama vaishyosau sachaparthiva sattamaha. समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः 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 समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः
समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः The previous line tau was there. Who are those two people? Samadhi nama Vaishyaha asau, and also that Parthiva Sattamaha. Parthiva Sattamaha like Purushottama. Purusheshu Uttamaha, Parthiveshu Uttamaha. The best among the kings, that is Surata. These two people, they approach the Muni. Kritva tutau yatha nyayam yatharham tena sambidam. कृत्वा तुतौ यथा न्यायं यथार्हन्तेन संविदम् कृत्वा तुतौ यथा न्यायं यथार्हन्तेन संविदम् कृत्वा तु तौ यथा न्यायं यथार्हं तेन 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 संविदम् दृष्ट्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् कृत्वा तु तौ यथा न्यायं यथार्थं तेन संविदम् कृत्वा तु तौ यथा न्यायं यथार्थं तेन संविदम् कृत्वा तु तौ यथा न्यायं यथार्हन्तेन संविदम् कृत्वा तु तौ यथा न्यायं यथार्हन्तेन संविदम् उपविष्टौ कथाश्चिच्चक्रतुर्वैश्य पार्थिवौ. The previous two sentences together, Sharanji. No, together we will do. उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्यपार्थिवौ उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्यपार्थिवौ उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्य पार्थिवौ उपविष्टौ कथाः काश्चित् Chakratur. चक्रवैश्य पार्थिवौ Upavishto kata kaschit. Yes, and the kaschich is that's okay. Kaschich chakratur vaishya parthivo. In your book you can mark like this, so easy to read. Upavishto kata kaschit chakratur vaishya parthivo. You can draw this lines and then break up so that you know the words, what word the word is there between, because sometimes it's a compound, sometimes sandhi. So if you know sandhi, it's fine. Otherwise, difficult. Otherwise, kachicha, kraturvai, shaparti, wow, it will be like that. Huh?
उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्य पार्थिवौ उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्य पार्थिवौ उपविष्टौ कथा काश्चित् चक्रतुर्वैश्य पार्थिवौ उपविष्टौ कथा काश्चित् चक्रतुर्वैश्य पार्थिवौ उपविष्टौ कथाः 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 काश्चित् चक्रतुर्वैश्य पार्थिवौ Kaschit Chakravarti is simple Sandhi, Shtuta Sandhi. Shtuta Sandhi. So here two people are there, therefore you will see all Dvivachan. Tau, Upavishtav, Vaishya Parthiva, like Ramo, Ramaha Ramo, Vaishya Parthiva, only Dvivachan will be the Vaishya. This is a compound. And the Chakratur, what is this Chakratur? What Chakra? Sudarshan Chakra? Or Chakra Golden Tea? What is the Chakra? Chakra is a Chakratuhu, is a Kriya Padam. So it's a lit lakara, remote past. You will see in all the Itihasa Puranas, remote lakara, remote in the sense of remote past. Lit lakara. Generally we learn that only at the end. So here you will see many places. Upavishta, okay, Chakratur. Previously also many that such words have gone. Chakratuhu, Jagmau, like that. In Gita it is there. Shankant Dadmau, Dagbuhu, in first chapter. These are lit lakara, remote past lakara. Kriya Padam it is. Okay. These two sentences will make, we can see the meaning together. That's why we didn't do that. Now we'll do together. Kritva tutau yatha nyayam yatharham tena samvidam upavrishtau katha khaschit chakratur vaishya parthibau. Shall I start with Samadhir Nama Vaishyo? That is done already. Okay. कृत्वा तुतौ यथा न्यायं यथार्हन्तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्य पार्थिवौ कृत्वा तुतौ यथा न्यायं यथार्हन्तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्य पार्थिवौ कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्य पार्थिवौ कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्य पार्थिवौ कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्य पार्थिवौ कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्य पार्थिवौ कृत्वा तुथौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथा काश्चित् चक्रतुर्वैश्य पार्थिवौ कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथा काश्चित् चक्रतुर्वैश्य पार्थिवौ Not yatha nyayan. Either nyayam or nyayai. Say न्यायैः nyayam. Nyayam is better. Okay. If you don't know, then nyayam is okay. Nakara will come. Not yatha nyayan.
कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्य पार्थिवौ कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्य पार्थिवौ कृत्वा तु तौ यथा न्यायं यथार्थन्तेन संविदम् उपविष्टौ ततः काश्चित् चक्रतुर्वैश्यपार्थिवौ कृत्वा तु तौ यथा न्यायं यथार्थन्तेन संविदम् उपविष्टौ ततः काश्चित् चक्रतुर्वैश्यपार्थिवौ कृत्वा तु तौ यथा न्यायै यथार्थन्तेन संविदम् उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्य पार्थिवो कृत्वा तु तौ यथा न्यायै यथार्थन्तेन संविदम् उपविष्टौ कथाः काश्चित् चक्रतुर्वैश्य पार्थिवो. So these two people, they approached the sage, Yatha Nyayam Yatharham, in keeping with the protocol. So when you go and meet a person, and that too is the Rishi here, Muni, Rukta Astam na gachet. When you go and meet a teacher or a Raja, they say, no, Rukta Astam na gachet. Whether they went with anything or not, we don't know. But there's a protocol to approach. When you approach the teacher, you cannot go with a Limca bottle and potato chips. You have to take a fruit, some fruit, something. So I don't know what they took, maybe in the forest, but I've taken some fruits or something, and then that's a protocol. And then they went and do namaskara. That is all is understood. Yatharnyayam yatharham, keeping the protocol. They went, approach, and did namaskara. Namaskara and all not mentioned. Yatharnyayam is in keeping the protocol. Yatharham, yatha yogyam. Then Upavishto, they said, and they kaschit. Kaschit is the word which we saw in our Sanskrit class. Ka ke kaha chit prataya, kaschit kataha. Some stories. They went and sat, and then they will not tell the problem immediately. Now, stay over you, what is the political situation, now who is party, everything they discuss, and slowly they will tell the problem. The moment you go and said, Swamiji, I have this problem, Swamiji, please say me, nobody will say, no. They have general discussion. So that's what kaschit kataha. They Upavishto, Kaschit Kataha, they talked, and then Chakratuhu means Kritavanto, Tau Vaishyaparthivo. Then first Raja speaks. Rajo Vacha Bhagavan Spamaham Prashtum Ichham Yekam Vadasvatat. राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् भगवंस्त्वामहं प्रष्टुमिच्छामेकं वदस्व तत् राजोवाच भगवन् स्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् भगवन् स्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् राजोवाच भगवं स्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् भगवं स्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् I don't know what I said. It is Bhagavan Swamaham or Bhagavan Swamaham. You don't do Sandhi, Bhagavan Swamaham. Not Bhagavan Swamaham. Nakara isn't, Sakara will not be there. Sandhi. I don't know what I said. Anyway. Bhagavan Swamaham is okay. Or Bhagavan Swamaham. Sakara should not be there. If you say Bhagavan, hey Bhagavan, Sambodhana, hey Rajan. But of course, this is a different, not Rajan Shabda. Nakara. Bhagavam Swamaham Prashtum. Or Bhagavan Swamaham. Okay. Nakara is pronounced, Sakara cannot be.
because in the place of nakara only sakara comes. So now both will come. Okay. Yeah, please start. राजोवाच भगवं स्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् भगवं स्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् राजोवाच भगवन् स्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् भगवन् त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् Sorry. Hmm. राजोवाच भगवन् स्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् भगवन् स्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् राजोवाच भगवं त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् भगवं त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखायन्मे मनसः स्वच्चित्तायत्तथां विना दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना दुःखाय यन्मे Yep. मनसस्वचित्तायत्ततां विना दुःखाय जन्मे स्वचित्तायत्ततां विना स्वचित्तायत्ततां विना दुःखाय स्वचित्तायत्ततां विना. Yeah. दुःखाय यन्मे मनसः स्वच्चिताय तथां विना दुःखाय यन्मे मनसः स्वच्चिताय तथां विना यत्ततां विना, not yatataam. यत्ततां विना. दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना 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 दुःखाय यन्मे मनस्वचित्तायत्ततां विना दुःखाय यन्मे मनस्वचित्तायत्ततां विना दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना Numbers are given like that, we'll do like that. Next line also we'll do. Mamatvam gatarajyasya rajyangyeshvakhileshvapi मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि I have a question, Sharanji. It has to start with dukkha and then end with khileshvapi, right? Because that will be one verse. It's not like the numbers are differing, but it's okay. But anyway, Rajovacha onwards we will do. Rajovacha is also one, but is also a mantra. But it's also considered to be a shloka only. Rajovacha. Okay. And this is 48th one is Ardha Shloka. And this is one full shloka. Correct. Okay. Yeah. Continue. मम
त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि मम त्वं गतराज्यस्य राजाङ्गेष्वखिलेष्वपि मम त्वं गतराज्यस्य राजाङ्गेष्वखिलेष्वपि Rajya, not Raja, Rajyang kingdom. मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि Rajovacha भगवंस्त्वामगं प्रष्टुमिच्छाम्येकं वदस्वतत दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि राजोवाच भगवंस्त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि राजोवाच भगवंस्त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखाय जन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि Is Yanme. You're राजोवाच saying Dukkaya Yanme. But last time also I heard Janme, not Ja, Yanme. Huh? I'm not sure whether I heard that Ja or Ya. Anyway. I might have Dukkaya. said Janme, yeah. राजोवाच भगवंस्त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वच्चिताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि राजोवाच भगवंस्त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचिताय ततां No, विना Swachitta, not Chitta. Meaning it change. स्वचित्त Swachitta yattatam यत्ततां vina. विना Okay. मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छामेकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना No, no. Swachitta, not Swachitta. Swachitta yattatam vina. दुःखाय
दुःखाययन्मे मनसः स्वचित्ताय ततां विना स्वचित्ताय ततां विना स्वचित्ताय तथा विना not swachchitta not swachchittaय ततां विना दुःखाययन्मे मनसः स्वचित्ताय तथा विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि भगवंस्त्वामहं प्रष्टुमिच्छामेकं वदस्व तत् दुःखाययन्मे मनसः स्वचित्ताय तथा विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि राजोवाच भगवन्त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राजाङ्गेष्वखिलेष्वपि राजोवाच भगवन्त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राजाङ्गेष्वखिलेष्वपि यत्ततां विना यत्तताम् आयत्ततां निरोधनम् इत्यर्थः कंट्रोल मैनेजमेंट आयत्तताम् ओके राजोवाच भगवन्स्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि राजोवाच भगवंस्त्वामहं और भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि राजोवाच भगवंस्त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि राजोवाच भगवंस्त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि राजा he told hey Bhagavan Sambodhana addressing the Muni. I want to ask you one thing. Aham prashtumichami, please tell sir. Me manasaha, mama manasaha dukkaya, my mind is sad. Swachitta ayatatamina, without control. I'm not able to manage my mind. It is extremely sad. Then the mamattam gatarajasya, that we will see. That next line. जानतोऽपि यथा ज्ञस्य किमे तन्मुनि सत्तमा जानतोऽपि यथा ज्ञस्य किमेतन्मुनि सत्तमा जानतोऽपि यथा ज्ञस्य किमेतन्मुनि सत्तमा जानतोऽपि यथाज्ञस्य किमेतन्मुनि सत्तमा जानतोऽपि यथाज्ञस्य किमेतन्मुनि सत्तमा sorry जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा
Next person. Renuka ji. जानतो जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोज्झितः अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोजितः अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोजितः अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोज्झितः अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोज्झितः अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोज्झितः अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोज्झितः अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोजितः अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोजितः तथा उज्जितः संदीयत. That dhatu ujjatu ujjati ujjataha ujjanti means dismissing, discarding, abandoning. Tata ujjitaha. Now जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्ततोज्झितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोजितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोजितः
जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्ततोज्झितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्भृत्यैस्ततो अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्ततोज्झितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्ततोऽपितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्ततोक्षितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोज्झितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोज्झितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोज्झितः जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्धारैर्भृत्यैस्तथोज्झितः. It is not ayancha. Many of you are saying ayancha, anuswara, you replacing by nakara. But I never talk like that. Huh? It is your choice. It's wrong. Either you say ayamcha or say properly ayancha. Anuswara should be replaced by the anunasika of the following letter. Ayancha. It is cha, cha, ja, ja, nya. Ayancha. Not ayancha. Not nakara. Then why do you struggle unnecessarily? You don't know, just say ayamcha. It's fine. Nothing wrong in that, right? You know, you tell. Otherwise, just say ayamcha. Right? Telling it wrongly, not required. No? Why do you struggle to pronouncing letters? Nakapana, alpapana itself is difficult. Then why this? You know, you tell. Otherwise, what letter follows? Not just to replace all anuswara by nakara. That is not correct. Right? To be replaced by savarna of the following letter. Ayancha, jabhain. That, yeah, that should come, not nakara. Similarly, mamad, twangatara, not mamad, twan, atakara wrong. Understand? That's why I don't take trouble to teach like that. So that because mistakes will happen. If you are not thorough, then mistake will happen. Because you should know what letter follows and accordingly replace. Right? Even speaking also like that. The speaker knows in advance what he's going to say. Therefore, he does sandhi and then he speaks. But Sanskritam is like that. What is going to speak the next word? Already he has in his mind. Therefore, he does sandhi. Whatever sandhi, utto sandhi, yatha sandhi, everything. You know. Okay. Just simply ayamcha is okay. Did you chant the full shloka? Did, right? Yeah. Muni Sattama, already we saw the word Sattama. Sattama is Uttama ityartaha. Muni Sattama, Purusha Sattama, Nripa Sattama, Parthiva Sattama, Sambodhanagi. E Muni Sattama. E Muni Nam, Munishu Uttama. So he says, Mama Rajya, Janato Pikata Rajya, my kingdom has gone, even though I know, but with regard to my kingdom, the entire kingdom, I have love for it. So I have, even though I know the Rajyam has gone, but still I have Mamatvam. Mamatvam is attachment. Attachment is there. Love for there for my kingdom. Similarly, I am the word referring to this person. Who is this person? That Vaishyaha, who is standing hereby, sitting hereby. He is also Nikritaha, driven out, discarded by Putra, Dara, and Nritya. Ujjitaha. Ujjita means discarded. Nikritaha, discarded, and he also was sent out. The Raja introduces.
Then the next shloka. Swajanena cha sam or san, your choice. San also okay, some also. Whichever is comfortably do it. Swajanena cha santyaktasteषु हार्दी तथाप्यति. स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति स्वजनेन च सन्त्यस्त्यक्तेषु हार्दी तथाप्यति स्वजनेन च सन्त्यक्तस्तेषु हार्दि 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 तथाप्यति स्वजनेन च सन्त्यक्तेषु स्तेषु हार्दि तथाप्यति स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यति एवमेष तथाहं च द्वाप्यत्यन्तदुःखितौ. one minute. Yes. द्वाप्यत्यन्तदुःखितौ. एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ. द्वौवपि अत्यन्तदुःखितौ. सन्धि. Yeah, please do. एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ द्वावप्यत्यन्तदुःखितौ एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ. It's going to take us for right now. Okay. Explosive. एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ एवमेष तथाहं च तावप्यत्यन्तदुःखितौ एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ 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 एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ
एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च संयक्तस्तेषु संत्यक्त not यक्त संत्यक्त सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च संत्यक्त स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च संत्यक्तस्तेषु हार्दिः तथाप्यति एवमेष तथाहं च दावप्यत्यन्तदुःखितौ स्वजनेन च संत्यक्तस्तेषु हार्दि तथाप्यति एवमेष तथाहं च दावप्यत्यन्तदुःखितौ स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च संत्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च संत्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ even though driven by our swajanena, by relatives. Hardi is Hridaya. Hardi, Hridi. There is love for them in the heart. Similarly, for this person also, Tata Evam Eshaha, Yesha referring to this, Vaishyaha, Samadhi, he also has got love for his people, though driven out by them, by Dara, Bhrityehi. So, though api atyanta dukkito, we both are extremely dukkito, sad. The next shloka. Drishta doshepi vishaye mamatva krishta manasau. दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ दृष्टदोषेऽपि विषये
ममत्वाकृष्टमानसौ दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ Next person. दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ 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 तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि तत्किमेतन्महाभागयन्मोहं ज्ञानिनोरपि यन्मोहो ज्ञानिनोरपि तत्किमेतन्महाभागयन्मोहो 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 ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहं यन्मोहो ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि दोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि
दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किन्मे तत्किमेतम् तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि विषये दृष्टदोषे अपि ममत्व आकृष्टमनसो. Even though we see the dosha defects in the Vishaya, but still attracted. Mind is attracted to them. Even though we know Jnani Noho, what Vibhakti, what Vachanam. Last class we saw, Sanskrit class. Jnanin Shabda, Sap. Jnani Noho, even though both of us are Jnanis, Jnani Noho. Jnani Noho api Shakti Bhakti Dvivachanam. Even though Samadhi, this merchant, and I, Sarata, the Raja, even though we both are Jnanis. Jnani means not all knowing. Even though we know, that is the meaning. Even though we know, but still, how this moha has come, how this moha is there. A Mahabhaga, we don't know. Knowing, we know this. We know at the same time we are overpowered by it. That's the meaning. Charanji, what is the moha of the Raja? Raja has also has attachment for the kingdom, and his servants and all. Now it's working for the enemies who occupy the kingdom now. But he still has attachment for the kingdom. His ministers and all, they have driven them out. In fact, they have become loyal to the conquerors. So therefore, he says. Okay, so he's worried about what's going to happen to his kingdom now that it's fallen on those. And also, yes, worried about them. Worried about people who have driven them out also. Kingdom and the treasure, everything. So the moha is there. Mamasya cha bhavat yesha vivekandhasya mudhata. ममास्य च भवत्येषा विवेकान्धस्य मूढता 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 ममास्य च
भवत्येषा विवेकान्धस्य मूढता ममास्य च भवत्येषा विवेकान्धस्य मूढता ममास्य च भवत्येषा विवेकान्धस्य मूढता ममास्य च भवत्येषा विवेकान्धस्य मूढता ममास्य च भवत्येषा विवेकान्धस्य मूढता. Yeah, that we can take another shloka, and that is over. Now the next shloka 46. Rishiruvacha. Now, Yesha Vivekandasya Mudata Mama. This Mudata, this ignorance, Andha Mudata, blind with ignorance. This Yesha, this Asya, Mama Asya. So it is there for me and for him. Even though we know, but still we are blind with this delusion. How is that? Iti is asking. Then Rishi says, Rishiruvacha Jnanamasti samastasya jantor vishaya gochare. ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे Ushaji. Kiranji. Okay, Kiranji, okay. ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे. Okay, that is also other shloka. The next shloka. Vishayascha mahabhagayati chaivam pratak pratak. विषयश्च महाभागयाति चैवं पृथक् पृथक् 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 विषयश्च महाभागयाति चैवं पृथक् पृथक्. In my book it is given as Vishaya. Virga is given. Okay, we can follow this one on this book, Gita Press. In this also they have given in the bottom that Vishaya is a part Footnote of is there. Patabheda is there. Okay. विषयाश्च महाभाग यान्तिं चैव पृथक् पृथक् विषयाश्च महाभाग यान्तिं चैवं पृथक् पृथक् विषयश्च महाभागयाति चैवं पृथक् पृथक् विषयश्च महाभागयाति चैवं पृथक् पृथक्
विषयश्च महाभाग याति चैवं पृथक् पृथक् विषयश्च महाभाग याति चैवं पृथक् पृथक् विषयश्च महाभागयाति चैवं पृथक् पृथक् विषयश्च भागयाति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्र दिवान्धाः प्राणिनः केचित् either you can split or kechid dratra, but I split. Okay, for a second, easy chanting. दिवान्धाः प्राणिनः केचित् रात्राबन्धास्तथा परे दिवान्धाः प्राणिनः केचिद्रात्राबन्धास्तथा परे दिवान्धाः प्राणिनः केचिद्रात्राबन्धास्तथा परे दिवान्दाः प्राणिनः केचिद्रात्राबन्धास्तथा परे दिवान्धाः प्राणिनः केचिद्रात्राबन्धास्तथा परे दिवान्दाः प्राणिनः केचित् रात्राबन्धास्तथा परे दिवान्दाः प्राणिनः केचित् रात्राबन्धास्तथा परे kechid then dratavandha tata pare is wrong. Either you have to say kechit or kechit ratravandha, not kechid dratavandha. That is wrong. केचित् रात्राबन्ध Otherwise, kechidatra, kechidatra, that is okay difficult. That's why I split there. This Divanda, Ratra, no? yeah, kechid ratra, kechid ratra, kechid. Okay, so not kechid dratra. That is wrong. Divanda pranina kechidhatra bandha satapare. Without pause you can do. Or you can split and there also I am not pausing there. Just making this one word. Kechid. Divanda pranina kechidhatra bandha satapare. If you are comfortable, do like that. Otherwise, kechid and ratra bandha satapare. Don't say kechid then dratra. That is wrong. Okay. दिवान्दा प्राणिनः केचिद्रात्राबन्धास्तथा परे दिवान्दा प्राणिनः केचिद्रात्राबन्धास्तथा परे दिवान्धा प्राणिनः केचिद्रात्राबन्धास्तथा परे दिवान्धा प्राणिनः केचिद्रात्राबन्धास्तथा परे दिवान्दाः प्राणिनः केचिदात्राबन्धास्तथा परे दिवान्धाः प्राणिनः केचिदात्राबन्धास्तथा परे Not datra, dratra, not datra. द्रात्र Not dratra, not datra. Okay. Kechidratra. केचिद्रात्रा It will not come. It will not fit in meter like that. That's why that kechid. दिवान्धाः प्राणिनः केचिदात्रा बन्धास्तथा परे Why I'm still struggling, huh? Divanda pranina kechid ratra bandha satapare. Is it not easy? दिवान्दाः प्राणिनः केचिद् रात्राबन्धास्तथा परे. That is easy. Sharanji, is it Kechit or Kechid when we break it down? Kechid. Just don't. Remember, once upon a time we learned. Kechid. Just don't. दिवान्धाः प्राणिनः केचिद् रात्राबन्धास्तथा परे दिवान्धाः प्राणिनः केचिद् रात्राबन्धास्तथा परे विषयश्च महाभागज्ञाति चैवं पृथक् पृथक्
दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे विषयश्च महाभागयाति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे विषयश्च महाभागयाति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे विषयाश्च महाभागयान्ति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे विषयाश्च महाभागयान्ति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे विषयश्च महाभागयाति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचित् रात्रावन्धास्तथा परे विषयश्च महाभागयाति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचित् रात्रावन्धास्तथा परे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचित् रात्रावन्धास्तथा परे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचित् रात्रावन्धास्तथा परे विषयश्च महाभागयाति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे विषयश्च महाभागयाति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद् रात्रावन्धास्तथा परे You can mark it Kechid and Ratra. Otherwise, also we can do. It's not difficult, but to start with may be difficult for you. That's why it's split there. Vishayascha mahabhagayati chaivam pratak pratak divanda pradina kechidhatra bandha satapare. When we do parayam, we can do like that. Learning, that's why Kechid and splitting. Okay. So we'll stop here. We'll see the meaning. Connected to the next line now. Okay. Next class. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Yadakshara Padabrashtam Matra Hinantu Yadbhavet Tatsarvam Kshamyatam Deva Prasida Parameshwara Prasida Parameshwari Om Tatsat Sarvam Brahmarpanamastu Dhanyavadah. धन्यवाद जी धन्यवाद आचार्य धन्यवाद शरण जी धन्यवादः शरण जी Thank you so much. Yeah.